के सभी प्रश्नों के संदर्भ में इस दूसरे भाग में अन्य प्रश्नों के बारे में यहाँ विचार करते हैं। तद्धिताः कीदृशं सूत्रम, संज्ञा सूत्रम, परिभाषा सूत्रम, विधि सूत्रम, अधिकार सूत्रम। तद्धिताः एतत् सूत्रम अस्ति, एतत् अधिकार सूत्रम अस्ति, अतः चतुर्षु घ इति उत्तरम सम्यक्। पुनः पंचगंगम इति पदे कः समासः? कर्मधारयः, द्विगुः, बहुव्रीहिः, अव्ययीभावः। नदीभिश्च इति सूत्रम् आगच्छति, पंचानां गंगानां समाहारः इति विग्रहः अपि आगच्छति, तेन अत्र अव्ययीभाव समासः, अतः घ उत्तरं सम्यक् अस्ति। पुनः अनश्च इति कीदृशं सूत्रम, संज्ञा सूत्रम, परिभाषा सूत्रम, विधि सूत्रम, अधिकार सूत्रम। अत्र ग उत्तरं सम्यक् अस्ति, विधि सूत्रम, अनश्च विधि सूत्रम अस्ति। अग्रे अतिहिमम् इति पदस्य विग्रहः किम्? अतिरिक्तं हिमं, ख हिमम् अतिरिच्य, ग हिमस्य अत्ययः, घ अधिकं हिमं। चतुर्षु कः? हिमम् अतिरिच्य, अतिहिमम्। अतः ख इति उत्तरं सम्यक् अस्ति। पुनः अग्रे चलामः। अव्ययीभावे चा काले इति कीदृशं सूत्रम, संज्ञा सूत्रम, परिभाषा सूत्रम, विधि सूत्रम, उत वा अधिकार सूत्रम। चतुर्षु विधि सूत्रम अस्ति, अतः ग इति सम्यक्। अव्ययीभावे चा काले विधि सूत्रम अस्ति। पुनः निद्रा संप्रति न युज्यते इति विग्रहस्य सामासिकं पदं किम्? अनिद्रम, पूर्णा न निद्रा, निद्रा न रोचते, अथवा अतिनिद्रम। एतेषु चतुर्षु अतिनिद्रम घ इति सम्यक्। निद्रा संप्रति न युज्यते इति विग्रहस्य सामासिकं पदं किम्? अतिनिद्रम। पुनः अग्रे चलामः। झयः कीदृशं सूत्रम, संज्ञा सूत्रम, परिभाषा सूत्रम, विधि सूत्रम, उत वा अधिकार सूत्रम। झयः इति विधि सूत्रम अस्ति। प्रायः एतादृशाः एव प्रश्नाः आगच्छन्ति, लघु लघु प्रश्नाः सन्ति, किन्तु तत्र सन्देहः भवति, अतः बहु विचारपूर्वकम् एव उत्तरं देयम्। अतः अत्र झयः अपि लघु सूत्रमस्ति, किन्तु महत्त्वपूर्ण सूत्रम्। झयः विधि सूत्रमस्ति। अग्रे शङ्कुलाखण्डः इति पदे कः समासः? अव्ययीभावः, तत्पुरुषः, द्वन्द्वः, बहुव्रीहिः। अत्र शङ्कुलया खण्डः इति विग्रहेण शङ्कुलाखण्डः इत्यस्मिन् पदे तत्पुरुषसमासः भवति, अतः अत्र शङ्कुलाखण्डः इति पदे तत्पुरुषसमासः अस्ति। ख उत्तरं सम्यक् अस्ति। अग्रे चलामः। सहरि इति पदस्य विग्रहः किम्? सहरिः हरिणा सार्धं, हरिसदृशं, हरेः सादृश्यं, सहरिः। चतुर्षु ग उत्तरं सम्यक् अस्ति, हरेः सादृश्यं। सहरि इति पदस्य विग्रहः वाक्यं हरेः सादृश्यं। पुनः अग्रे चलामः। सतृणम् अत्ति इति पदस्य विग्रहः किम्? तृणम् अपि अत्ति, तृणम् अपि परित्यज्य, तृणम् अपि परित्यक्त्वा, पूर्णं तृणम् अत्ति। चतुर्षु ख उत्तरं सम्यक्। तृणम् अपि परित्यज्य सतृणम् अत्ति इति पदं भवति। अग्रे चलामः। द्वियमुनम्
इत्यस्मिन् पदे केन सूत्रेण समासः भवति? संख्या पूर्वो द्विगुः, द्विगुश्च नदीभिश्च द्विगुरेकवचनम्। अत्र द्वियमुनं द्वयोः यमुनयोः समाहारः द्वियमुनं पदं भवति। अतः अत्र नदीभिश्च सूत्रेण समासः अस्ति। अतः ग उत्तरं सम्यक् अस्ति। अग्रे सचक्रम् इति पदस्य विग्रह किम्? चक्रेण युगपत्, चक्रेण सहितं, चक्रेण सार्धं, चक्रस्य सहितं। चतुर्षु ग यत् पदमस्ति चक्रेण युगपत् सचक्रम् इति पदं भवति। अतः ग उत्तरं सम्यक् अस्ति। एवमेव सक्षत्रम् इति पदे केन सूत्रेण समासः भवति? अनश्च सहसुपा तद्धिताः अव्ययी भावे चा काले। अत्र चतुर्षु अव्ययी भावे चा काले इति यत् सूत्रम् अनेन सूत्रेण सक्षत्रम् इति पदं भवति। अतः सक्षत्रम् इत्यस्मिन् पदे अव्ययी भावे चा काले इति सूत्रेण समासः भवति। अग्रे ससखी इति पदस्य विग्रहः किम्? सखी सहितं, सख्या सह, सदृशः सख्या, सखी सदृशम्। अत्र ग विकल्पः उत्तमः। सदृशः सख्या ससखी अव्ययीभाव समासः अस्ति। अतः ससखी इति पदस्य विग्रहः सदृशः सख्या। अग्रे चलामः। प्रतिविपाशम् इति पदस्य विग्रहः किम्? प्रत्येकं विपाशा, विपाशायाः प्रति, विपाशायाः अभिमुखम् उक्तेषु नास्ति। अत्र उत्तरं सम्यक् अस्ति। विपाशायाः अभिमुखं प्रतिविपाशम्। अतः ग विकल्पः सम्यक् अस्ति। अग्रे पंचमी भयेन कीदृशं सूत्रमस्ति? अपादानकारकं सूत्रं, परिभाषा सूत्रं, विधि सूत्रम् उत वा अधिकार सूत्रम्। चतुर्षु एतत् विधि सूत्रमस्ति। पंचमी भयेन विधि सूत्रम् अस्ति। ग विकल्पः सम्यक् अस्ति। अग्रे शरदः समीपम् इति विग्रहस्य सामासिकं पदं किम्? शरदः अनन्तरं, शरदा सार्धम्, उपशरदं, सह समीपम्। अत्र ग विकल्पः उत्तमः, सम्यक् अस्ति। शरदः समीपम्, उपशरदम् इति पदमस्ति। अग्रे अध्यात्मम् इति पदस्य विग्रहः किम्? अधि आत्मा, अधि आत्मानम्, आत्मनि, आत्मानम् अधि। चतुर्षु ग विकल्पः उत्तमः। आत्मनि इत्येव अस्य अध्यात्मम् इति पदस्य विग्रहः अस्ति। आत्मनि ग विकल्पः उत्तमः। अग्रे राज्ञः समीपम् इति विग्रहस्य समासपदं किम्? राज्ञा सार्धं, राज्ञः निकटम्, उपराजं, राजा समीपम्। चतुर्षु उपराजम् इति पदं सम्यक् अस्ति। राज्ञः समीपम्, उपराजम्। अग्रे उक्तेषु संज्ञासूत्रम् अस्ति। तत्पुरुषः, षष्ठी, द्विगुश्च नस्तद्धिते। चतुर्षु सूत्रेषु द्विगुश्च इति यत् सूत्रं तत् संज्ञासूत्रम् अस्ति। द्विगुश्च संज्ञासूत्रम् अस्ति इति ध्यानेन अत्र पठनीयम्। अग्रे तत्पुरुषः कीदृशं सूत्रमस्ति? संज्ञासूत्रमस्ति, परिभाषासूत्रमस्ति, विधिसूत्रमस्ति उत वा अधिकारसूत्रमस्ति। तत्पुरुषः अधिकारसूत्रम् अस्ति।
तत्पुरुषः अधिकारसूत्रम्। अग्रे धान्यार्थः इत्यस्य लौकिकविग्रहः किम्? धान्यस्य अर्थः, धान्येन अर्थः, धान्यम् अर्थं, धान्यात् अर्थः। अत्र चतुर्षु ग विकल्पः उत्तमः। धान्यम् अर्थं धान्यार्थः, अत्र ख विकल्पः उत्तमः। अग्रे चलामः। शङ्कुलाखण्डः इति पदस्य अलौकिकविग्रहः किम्? अत्र ध्यानेन पठितव्यं। शङ्कुलाखण्डः इति पदस्य अलौकिकविग्रहः किम्? बहुधा लौकिकविग्रहमेव जानन्ति छात्राः, अलौकिकविग्रहविषये न पठन्ति। अतः एतदपि अत्र अध्ययनीयमस्ति। शङ्कुलाखण्डः, शङ्कुलासु खण्डसु, शङ्कुलाटा खण्डटा, शङ्कुला अं खण्डटा, शङ्कुलाटा खण्डसु। अत्र ग विकल्पः उत्तमः। शङ्कुला अं खण्डटा, अत्र शङ्कुला खण्डः भवति। ग विकल्पः शङ्कुला अं खण्डटा इति। अग्रे हरित्रातः इत्यस्मिन् पदे केन सूत्रेण समासः भवति? नस्तद्धिते, कर्तृकरणे कृता बहुलं, झयः, तृतीया तत्कृतार्थे गुणवचनेन। अत्र चतुर्षु ख सूत्रं यत् कर्तृकरणे कृता बहुलम्, अनेन सूत्रेण हरित्रातः इति समासपदं भवति। अतः हरित्रातः इति कर्तृकरणे कृता बहुलं सूत्रेण समासपदं भवति। अग्रे भूतबलिः इति पदस्य विग्रहः किम्? भूतानां बलिः, भूतेन बलिः, भूतं बलिः, भूतेभ्यो बलिः। अत्र चतुर्थः विकल्पः भूतेभ्यो बलिः, भूतबलिः इति भवति। अतः घ उत्तरं सम्यक् अस्ति। यूपदारु इति पदस्य विग्रहः किम्? यूपेन दारु, यूपस्य दारु, यूपं दारु, यूपाय दारु। अत्र चतुर्थः विकल्पः उत्तमः। यूपाय दारु, यूपदारु इति। अग्रे चलामः। चोरभयम् इति पदे केन सूत्रेण समासः? भृत्रार्थानां भयहेतुः, चोरात् भयं, पंचमी भयेन, भूतेभ्यो बलिः। अत्र पंचमी भयेन इति यत् सूत्रं तत् सत्यम्। अनेन सूत्रेण चोरभयम् इत्यस्मिन् पदे समासः भवति। अग्रे गोसुखम् इति पदस्य विग्रहः किम्? गवां सुखं, गोषु सुखं, गोभ्यः सुखं, गां सुखम्। अत्र तृतीयः विकल्पः ग नामकः गोभ्यः सुखं, गोसुखम् इति उत्तरं सम्यक् अस्ति। अग्रे पंचम्याः स्तोकादिभ्यः कीदृशं सूत्रमस्ति? संज्ञासूत्रं, परिभाषासूत्रं, विधिसूत्रम् उत वा अधिकारसूत्रम्। अत्र चतुर्षु विधिसूत्रमस्ति। अतः पंचम्याः स्तोकादिभ्यः विधिसूत्रमस्ति। ग विकल्पः सत्यम्। अग्रे पूर्वकायः इत्यस्य लौकिकविग्रहः किम्? पूर्वकायः, पूर्वस्य कायः, पूर्वस्य कायस्य, पूर्वं कायस्य, पूर्वं कायम्। अत्र ग विकल्पः सत्यं विकल्पः अस्ति। पूर्वकायः पूर्वं कायस्य पूर्वकायः इत्येव भवति। अनेन क्रमेण समास प्रकरणे बहवः प्रश्नाः आगच्छन्ति। अद्य द्वितीयः क्रमः, एवमेव अग्रेपि बहवः प्रश्नाः अत्र मया निर्मिताः सन्ति। क्रमशः शृङ्खलायाम् आगमिष्यन्ति। अनेन पश्यन्तु। अत्र सब्स्क्रैब् अपि कुर्वन्तु। वेदविद्या डुहकी नामकं यद् यूट्यूब् चैनल् अस्ति, अनेन अग्रे यद् आगमिष्यति तत् शीघ्रमेव
भवतः पार्श्वे गमिष्यति। वेदविद्या डुहगी चैनल सब्स्क्राइब कृत्वा प्रतीक्षां कुर्वन्तु तावत्। जयतु संस्कृतं, जयतु भारतं, शुभं भवतु।